धारावाहिकं गीताप्रश्नोत्तरं पञ्चदशोऽध्यायः। लेखकः श्रीनारदोपाध्यायः। अर्जुन उवाच। भगवन् ब्रह्मणः अमृतादीनां च आधारः अहमेवास्मि इत्युक्तं त्वया, परन्तु अस्य संसारस्य आधारः कोऽस्ति? श्रीकृष्ण उवाच। अहो, अस्य संसारस्य आधारोऽपि अहमेव अस्मि अर्जुन। मन्यस्व, अयम् अश्वत्थवृक्षः ऊर्ध्वमूलः अधः शाखश्च। अस्य आदेः अन्तस्य ज्ञानाभावात् तथा प्रवाहरूपेण नित्यत्वात् अयम् अव्ययः कथ्यते। वैदिकानि सकामानुष्ठानानि अस्य पर्णानि उच्यन्ते। इत्थं प्रकारेण यः संसारवृक्षं यथावत् जानाति सः हि वेदज्ञः आख्यायते। तर्हि अयं संसारवृक्षः कीदृग वर्तते भगवन्? पार्थ, अस्य संसारवृक्षस्य सत्त्वं रजः तमः चेति येभिः त्रिभिर्गुणैः शाखाः प्रवृद्धाः सन्ति, तथा एताः शाखाः अधः मध्ये ऊर्ध्वं सर्वत्र च प्रसृताः वर्तन्ते। शब्दः, स्पर्शः, रूपं, रसः, गन्धः च एते पञ्चविषयाः अस्य वृक्षस्य शाखानां नवनवप्रबालाः जायमानाः सन्ति। परम् एतासां शाखानां मूलं तु अयमेव मनुष्यलोकः वर्तते। यतो हि अस्मिन्नेव लोके कृतकर्मणां फलं सर्वेषु लोकेषु भुज्यते। भगवन्, वृक्षस्य अस्य स्वरूपं कीदृशम्? भारत, मनुष्याः अस्य संसारवृक्षस्य यथा सत्यं सुन्दरं सुखदायि च स्वरूपं पश्यन्ति, तथा स्वरूपं सम्यक् चिन्तनेन न प्राप्यते। अस्य न आदिः न अन्तः न वा सम्यक् स्थितिः स्यात्। भगवन्, तर्हि तस्मात् सम्बन्धविच्छेदार्थं मनुष्येण किं करणीयं भवेत्? तदर्थं मनुष्येण तादात्म्यं, ममत्वं, कामना इत्यादि रूपाभिः शाखाभिः दृढमूलं येनं संसारवृक्षम् असङ्गतारूपेण शस्त्रेण चित्वा परमपदरूपः परमात्मा अन्वेषणीयः। प्रभो, यदि परमात्मनः अन्वेषणे कश्चन असमर्थः स्यात्, तर्हि सः किं कुर्यात्? हे धनञ्जय, यं परमात्मानं प्राप्य मनुष्यः पुनः अस्मिन् संसारे नागच्छति, यस्माच्च अनादिकालतः इयं सृष्टिः प्रसृता वर्तते, सः मनुष्यः तम् अनादिनारायणं परमात्मानम् एव शरणं गच्छेत्। परमात्मनि अनेन शरणेन किं भवेत् भगवन्? अर्जुन, ये मनुष्याः परमात्मनि शरणापन्नाः भवन्ति ते मानमोहरहिताः भवन्ति इति विद्धि। कारणम् अनासक्तेषु तेषु ममत्वादिदोषाः न तिष्ठन्ति। ते सम्पूर्णतया कामनारहिताः भवन्ति। सुखदुःखरूपद्वन्द्वैः रहिताः सन्तः अविनाशी पदं प्राप्नुवन्ति। हे प्रभो, तत् अविनाशी पदं कीदृशं भवति? सूर्यः, चन्द्रः, अग्निः इत्यादयः ज्योतिष्मन्तः प्रकाशकाः यत्र प्रकाशयितुम् अक्षमाः, यत्र गत्वा मनुष्याः पुनः संसारे न प्रत्यागच्छेयुः, तद् अविनाशी पदमेव मदीयं धामास्ति। भगवन्, ततः प्रत्यागम्य पुनः संसारे कथं वा ते नागच्छन्ति? हे भारत, अस्मिन् संसारे अवस्थितः जीवभूतः अयम् आत्मा अनादिकालतः ममैव अंशः वर्तते। तस्मात् मां प्राप्य सः पुनः संसारे नागच्छति। परन्तु अस्य भ्रमः यत् प्रकृत्याः कार्याणि मनः इन्द्रियाणि च सः स्वकीयानि मन्यते। यद्यपि इन्द्रियादीनि सह स्वकीयानि एव मन्यतां नाम, तथापि तेन ममत्वेन किं स्यात् भगवन्? पश्य अर्जुन,
यथा वायुः गन्धस्थानात् गन्धं गृहीत्वा नयति तद्वत् इन्द्रियाणां स्वामी अयं जीवात्मापि यत् शरीरं त्यजति तस्मात् मनसा सह इन्द्रियाणि गृहीत्वा अन्यत् शरीरं प्रविशति अर्थात् जन्ममरणश्रुतिम् अधिगच्छति। तत् प्राप्य तत्र सः किं कुर्यात् भगवन्? तत्र चेत् सः मनः अवलम्ब्य श्रोत्रं त्वक् नेत्रं रसना नासिका चेति पञ्चेन्द्रियैः शब्द स्पर्श रूप रस गन्धान् एतान् विषयान् सरागं सेवते। रागपूर्वकं सुखासक्त्या वा अनेन विषयसेवनेन किं भवेत् भगवन्? हे भारत, शरीरं त्यजन् शरीरे तिष्ठन् विषयान् भुञ्जानः च त्रिभिर्गुणैः युक्तः सन्नपि जीवात्मा स्वरूपेण निर्लिप्तोऽस्ति इत्येवं प्रकारेण रागपूर्वकं विषयाणां सेवितारः विमूढाः न जानन्ति। तत्तु तत्त्ववेत्तारः हि जानन्ति। अस्तु भगवन्, परं तज्ज्ञाननेत्रं कस्य प्रकाशते, कस्य च नैव प्रकाशते? हे भारत, यैः मनुष्यैः स्वकीयम् अन्तःकरणं स्वच्छीकृतमस्ति अर्थात् शोधितमस्ति उताहो नित्यप्राप्ततत्त्वम् आदृतम् अस्ति एतादृशाः यत्नशीलाः योगिनः आत्मनि स्थितं तत्त्वं जानन्ति अर्थात् तेषां ज्ञाननेत्रं प्रकाशते। परन्तु यैः स्वकीयम् अन्तःकरणं न शोधितम् अर्थात् स्वतः प्राप्तविवेकः न आदृतः एतादृशाः अविवेकिनः यतमानाः सन्तोऽपि तत्त्वमिदं न जानन्ति अर्थात् तेषां ज्ञाननेत्रं न प्रकाशते न उद्घटते वा। भगवन्, त्वया यत् आत्मनि स्थितं तत्त्वम् उक्तं वस्तुतः तत् किम्? अर्जुन, तत् तत्त्वं तु अहमेव अस्मि अर्थात् मामेव विद्धि। सूर्यगतं यत् तेजः तत् अखिलं जगत् प्रकाशयति। यत् तेजः चन्द्रमसि अग्नौ च विद्यते तत् तेजः नापरस्य कस्यापि स्यात् अपि तु ममैव वर्तते अर्थात् अहमेव सूर्ये चन्द्रमसि अग्नौ च तेजोरूपेण स्थितः सन् सर्वं जगत् प्रकाशयामि। तव अन्यत् किं कार्यं स्यात् भगवन्? शृणु पार्थ, पृथिव्याम् आविश्य स्वबलेन सर्वान् प्राणिनः धारयामि। रसमयः चन्द्रमाः च भूत्वा सर्वाः ओषधीः पुष्णामि। अन्यत् च किं करोषि भगवन्? पार्थ, समस्तप्राणिनां शरीरस्थितः सन् अहमेव प्राणापानसमायुक्तः वैश्वानरः अर्थात् जठराग्निः भूत्वा तैः आश्रितं भोज्य पेय चोष्य लेह्यरूपं चतुर्विधम् अन्नं पचामि। विलक्षणता अन्यापि तव का स्यात् भगवन्? मम विलक्षणताः अनन्ताः एव स्युः अर्जुन। तत्सर्वमत्र वक्तुं कथं वा शक्नुयाम्? तथापि काश्चित् मद्विशेषताः शृणु पार्थ। अहमेव सर्वेषां प्राणिनां हृद्देशे निवसामि। मत्तः एव तेषु स्मृतिर्ज्ञानम् अपोहनं च भवति अर्थात् संशयादिदोषाणां नाशः भवति। सर्वैः वेदैः अहमेव वेद्योऽस्मि। वेदतत्त्वस्य निर्णायकः ज्ञाता च अहमेव अस्मीति एवं जानीहि भारत। भगवन्, त्वं केषु विराजसे, ते के स्युः? अर्जुन, यः विनाशी सः क्षरः एवं यः अविनाशी सः अक्षरः आख्यायते। एतौ क्षराक्षरौ द्वौ पुरुषौ स्तः। तयोः क्षरः नाम दृश्यमानानि इमानि सर्वाणि भूतानि अथवा प्राणिनां शरीराणि। एवञ्च अक्षरः इत्युक्ते कूटस्थः जीवात्मा इति ज्ञायताम्।
उत्तमः पुरुषस्तु अन्यः कश्चन वर्तते इति श्रूयते, परन्तु त्वं कोऽसि भगवन्? अहो, सः उत्तमपुरुषः तु नान्यः कोऽपि अर्जुन, अहमेवास्मि। अहं तु क्षराद् अतीतः एवास्मि सदा, तथा च अक्षरादपि उत्तमोऽस्मि। अतः लोके वेदे च अहं पुरुषोत्तमनाम्ना प्रसिद्धोऽस्मि। भगवन्, त्वं पुरुषोत्तमोऽसि इति तु तव कथनेन ज्ञातं मया, परन्तु अनेन मनुष्यस्य कः लाभः? भारत, यः मोहासक्तिभिः रहितः मनुष्यः मां पुरुषोत्तमं जानाति सः सर्वं यः भवति, अर्थात् तस्य न किमपि ज्ञातव्यं प्राप्तव्यं वा अवशिष्यते। तस्मात् सः सर्वतोभावेन मामेव भजति, एवमेव सदैव मयि एव संलग्नः भवति। मनुष्यस्य त्वयि संलग्नतायाः परिणामः कः प्रभो? हे निर्मल अर्जुन, त्वामुद्दिश्य मया यदुक्तं तद् अत्यन्तं गोपनीयं वर्तते। त्वया मद्वचनं सम्यक् ज्ञातं स्यादिति ऊहे अहम्। परम् एतज् ज्ञात्वा मद्भक्तः ज्ञातज्ञातव्यः, कृतकृत्यः, प्राप्तप्राप्तव्यश्च भवतीति नात्र संशयः इति। शुभम्। इति श्रीमद्भगवद्गीता मूलग्रन्थस्य आधारेण सज्जीकृते गीताप्रश्नोत्तरेऽस्मिन् पुरुषोत्तमयोगः नाम 15. सम्पूर्णः। श्रीकृष्णार्पणमस्तु।